ॐ नमः श्रीमद्दिव्यलक्ष्मी नृसिंह सहस्रनाम स्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः श्रीलक्ष्मी नृसिंहो देवता अनुष्टुप् छन्दः श्रीनृसिंह परमात्मा बीजम् लक्ष्मीर्माया शक्तिः जीवो बीजम् बुद्धिशक्तिः उदानवायुबीजम् सरस्वती शक्तिः व्यञ्जनानि बीजानि स्वराशक्तयः ॐ श्रौं ह्रीं इति बीजानि ॐ श्रीं हं आं इति शक्तयः विकीर्णनकदंष्टायुधाये कीलकम् अकारादिति बोधकम् श्रीलक्ष्मी नृसिंह प्रसाद सिद्ध्यर्थे श्रीलक्ष्मी नृसिंह सहस्रनाम स्तोत्रमन्त्रजपे विनियोगः। अतः हृदयादिन्यासः। ॐ श्रीलक्ष्मी नृसिंहाय नमः, अङ्गुष्ठाभ्यां नमः। ॐ वज्रनखाय नमः, तर्जनीभ्यां नमः। ॐ महारुद्राय नमः, मध्यमाभ्यां नमः। ॐ सर्वतोमुखाय नमः, अनामिकाभ्यां नमः। ॐ विकटास्याय नमः, कनिष्ठिकाभ्यां नमः। ॐ वीराय नमः, करतलकरपृष्ठाभ्यां नमः। एवं हृदयादिन्यासः। अथ दिग्बन्धः। ॐ ऐं ह्रीं दिशं सुदर्शनेन बध्नामि नमश्चक्राय स्वाहा। ॐ आग्नेयीं दिशं सुदर्शनेन बध्नामि नमश्चक्राय स्वाहा। ॐ यां यां दिशं सुदर्शनेन बध्नामि नमश्चक्राय स्वाहा। ॐ नैऋतीं दिशं सुदर्शनेन बध्नामि नमश्चक्राय स्वाहा। ॐ वारुणीं दिशं सुदर्शनेन बध्नामि नमश्चक्राय स्वाहा। ॐ वायवीं दिशं सुदर्शनेन बध्नामि नमश्चक्राय स्वाहा। ॐ कौबेरीं दिशं सुदर्शनेन बध्नामि नमश्चक्राय स्वाहा। ॐ ऐशानीं दिशं सुदर्शनेन बध्नामि नमश्चक्राय स्वाहा। ॐ ऊर्ध्वां दिशं सुदर्शनेन बध्नामि नमश्चक्राय स्वाहा। ॐ अधस्तात् दिशं सुदर्शनेन बध्नामि नमश्चक्राय स्वाहा। अथ ध्यानम्। सत्यज्ञानसुखस्वरूपममलं क्षीराब्धिमध्ये स्थितम् योगरूढमतिप्रसन्नवदनं भूषा सहस्रोज्ज्वलम् द्रक्ष्यं चक्रपिनाकशापयवरान् बिभ्राणमर्कच्छविम् छत्रीदूतफणीन्द्रमिन्दुतपदं लक्ष्मी नृसिंहं भजे। उपास्महे नृसिंहाख्यं ब्रह्म वेदान्तगोचरम् भूयो लालित संसारच्छेदहेतुं जगद्गुरुम्। ब्रह्मोवाच। ॐ ह्रीं श्रीं ऐं ह्रौं। ॐ नमो नारसिंहाय वज्रदंष्ट्राय वज्रिणे वज्रदेहाय वज्राय नमो वज्रनखाय च वासुदेवाय वन्द्याय वरदाय वरात्मने वरदाभयहस्ताय वराय वररूपिणे वरेण्याय वरिष्ठाय श्रीवराय नमो नमः। प्रह्लादवरदायैव प्रत्यक्ष वरदाय च परात्परपरेशाय पवित्राय पिनाकिने पावनाय प्रसन्नाय पाशिने पापहारिणे पुरुष्टुताय पुङ्गाय पुरुहूताय ते नमः। तत्पुरुषाय तथ्याय पुराणपुरुषाय च पुरातसे पूर्वजाय पुष्कराक्षाय ते नमः। पुष्पहासाय हासाय महाहासाय शाङ्गिने सिंहाय सिंहराजाय जगन्वश्याय ते नमः। अट्टहासाय रोषाय जनवासाय ते नमः। भूतावासाय भासाय श्रीनिवासाय कट्टिने खड्गजिह्वाय सिंहाय खड्गवासाय ते नमः। नमो मूलादिवासाय धर्मवासाय दण्डिने धनञ्जयाय धन्याय नमो मृत्युञ्जयाय च शुभञ्जयाय सूत्राय नमः शत्रुञ्जयाय च निरञ्जनाय धीराय निर्गुणाय गुणाय च निष्प्रपञ्चाय निर्वाणप्रदाय विविधाय च निरालम्बाय नीलाय निष्कलाय कलाय च निमेषाय निबन्धाय निमेषगमनाय च निर्बन्धाय निराशाय निश्चयाय निराय च निर्मलाय निबन्धाय निर्मोहाय निराकृते नमो नित्याय सत्याय सत्कर्म निरताय च सत्यध्वजाय मुञ्जाय मुञ्जकेशाय केशिने हरीराय दशेषाय गुणाकेशाय वै नमः। सुखेशायोर्वभेषाय केशि संहारकाय च जलेशाय स्थलेशाय पद्मेशायुग्ररूपिणे कुशेषयाय कूलाय केशवाय नमो नमः। सूक्तिकर्णाय सूक्ताय रक्तजिह्वाय रागिणे दीप्तरूपाय दीप्ताय प्रदीप्ताय प्रभूमिने प्रच्छिन्नाय प्रभूताय प्रभवे विभवे नमः। प्रपञ्चनाय भाण्डाय प्रमाया प्रमिताय च प्रकाशाय प्रतापाय प्रज्वालायोज्ज्वलाय च ज्वालामालास्वरूपाय ज्वलज्जिह्वाय ज्वालिने महोज्ज्वलाय कालाय कालमूर्तिधराय च कालान्तकाय कल्पाय कलनाय कृते नमः। कालचक्राय शक्राय वषट्चक्राय चक्रिणे अक्रूराय कृतान्ताय विक्रमाय क्रमाय च कृतिने कृत्तिवासाय कृतज्ञाय कृतात्मने सङ्क्रमाय च कृत्ताय क्रान्तलोकत्रयाय च अरूपाय स्वरूपाय हरये परमात्मने अजयायादिदेवाय अक्षयाय क्षयाय च अघोराय सुघोराय घोरघोरतराय च नमोऽस्त्वघोरवीर्याय नसद्घोराय ते नमः। घोराध्यक्षाय दक्षाय दक्षिणार्याय शम्भवे अमोघाय गुणौघाय अनघायाघहारिणे मेघनादाय नादाय तुभ्यं मेघात्मने नमः। मेघवाहनरूपाय मेघश्यामाय मालिने व्यालयज्ञोपवीताय व्याघ्रदेहाय वै नमः। व्याघ्रपादाय च व्याघ्रधर्मिणे कामकाय च विकटास्याय वीराय विष्टरश्रवसे नमः। विकीर्णनखदंष्ट्राय नखदंष्ट्रायुधाय च विष्मक्सेनाय सेनाय विह्वलाय बलाय च विरूपाक्षाय वीराय विशेषाक्षाय साक्षिणे वीतशोकाय विस्तीर्णवदनाय नमो नमः। विधानाय विधेयाय विजयाय जयाय च विबुधाय विभावाय नमो विश्वम्बराय च वीतरागाय विप्राय वितङ्गनयनाय च विपुलाय विनीताय विश्वयोने नमो नमः। विडम्बनाय वित्ताय विष्णुताय वियोनये विह्वलाय विभागाय नमो व्याहुतये नमः। विलासाय विकल्पाय महाकल्पाय ते नमः। बहुकल्पाय कल्पाय कल्पातीताय शिल्पिने कल्पनाय स्वरूपाय फणिकल्पाय वै नमः। तदिप्रभाय भाष्याय तरुणाय तरस्विने तपनायन्तरिक्षाय तापत्रयहराय च तारकाय तमोघ्नाय तत्त्वाय च तपस्विने तक्षकाय तनुत्राय तटिनेतरदाय च शतरूपाय शान्ताय शतधाराय ते नमः। शतपत्राय दाक्षाय स्थितये शतमूर्तये शतक्रतुस्वरूपाय शाश्वताय शतात्मने नमः। सहस्रशिरसे सहस्रवदनाय च सहस्राक्षाय देवाय दिशा श्रोत्राय ते नमः। नमः सहस्रजिह्वाय महाजिह्वाय ते नमः। सहस्रनामधेयाय सहस्रजठराय च सहस्रबाहवे तुभ्यं सहस्रचरणाय च सहस्रार्कप्रकाशाय सहस्रायुधधारिणे नमः। स्थूलाय सूक्ष्माय सुसूक्ष्माय नमो नमः। सुक्षुण्णाय सुभिक्षाय सुराध्यक्षाय शौरिणे धर्माध्यक्षाय धर्माय लोकाध्यक्षाय वै नमः। प्रजाध्यक्षाय शिक्षायै विपक्षक्षयमूर्तये कालाध्यक्षाय तीक्ष्णाय मूलाध्यक्षाय ते नमः। अधोक्षजाय मित्राय सुमित्रा वरुणाय च शत्रुघ्नाय अविघ्नाय विघ्नकोटिहराय च रक्षोघ्नाय तमोघ्नाय भूतघ्नाय नमो नमः। भूतपालाय भूताय भूतावासाय भूतये भूतवेतालकालाय भूताधिपतये नमः। भूतग्रह विनाशाय भूतसंयमिने नमः। महाभूताय भुगवे सर्वभूतात्मने नमः। सर्वारिष्टविनाशाय सर्वसम्पत्कराय च सर्वाधाराय सर्वाय सर्वार्तिहरये नमः। सर्वदुःखप्रशान्ताय सर्वसौभाग्यदायिने सर्वज्ञायाप्यनन्ताय सर्वशक्तिधराय च सर्वैश्वर्यप्रदात्रे च सर्वकार्यविधायिने सर्वज्वरविनाशाय सर्वरोगापहारिणे सर्वाम्बिचारहन्त्रे च सर्वैश्वर्यविदायिने पिण्डाक्षायैकशुण्डाय त्रिशुण्डाय मरीचये बहुशुण्डाय शुण्डाय महाशुण्डाय ते नमः। माङ्गल्याय मनोज्ञाय मन्तव्याय महात्मने महादेवाय देवाय मातुलिङ्गधराय च महामाया प्रसूताय प्रस्तुताय च मायिने अनन्तानन्तरूपाय मायिने जलशायिने महोदराय मन्दाय मदनाय मदाय च मधुकैटभहन्त्रे च माधवाय मुरारये महावीर्याय धैर्याय चित्रवीर्याय ते नमः। चित्रकूर्माय चित्राय नमस्ते चित्रभानवे मायातीताय मायायै महावीराय ते नमः। महातेजाय धीराय तेजोधाम्ने च धीजिने तेजोमय नृसिंहाय नमस्ते चित्रभानवे महादंष्ट्राय दुष्टाय नमः पुष्टिकराय च शिपिविष्टाय हृष्टाय पुष्टाय परमेष्टिने विशिष्टाय च शिष्टाय कनिष्ठायेष्टधायिने नमो ज्येष्ठाय श्रेष्ठाय दुष्टायामिततेजसे अष्टान्तव्यस्तरूपाय सर्वदुष्टान्तकाय च वैकुण्ठाय विकुण्ठाय केशिकण्ठाय ते नमः। खण्डीरवाय कुण्ठाय निष्कटाय हठाय च सत्त्वोद्रिक्ताय कृष्णाय मुख्यदुस्सामधाय च ऋतुत्मजाय वज्राय मन्त्रराजाय मन्त्रिणे त्रिनेत्राय त्रिवर्गाय त्रिधाम्ने च त्रिशूलिने त्रिकालज्ञानरूपाय त्रिदेहाय त्रिधात्मने नमस्त्रिमूर्तिवन्द्याय त्रितत्त्वज्ञानिने नमः। अक्षोभ्याय निरुद्धाय अप्रमेयाय भानवे अमृताय अनन्ताय अमितायामितौजसे अपमृत्युविनाशाय अपस्मादविघातिने अन्नदायान्नरूपाय अन्नायान्नभुजे नमः। नाद्याय निरवध्याय वेद्याय अद्भुतधर्मणे सद्योजाताय सङ्गाय वैद्युताय नमो नमः। आत्मातीताय सत्त्वाय भागतीताय भग्निने वागीश्वराय गोपाय मोहिताय गवाम्पते गन्धर्वाय गम्भीराय गर्जितायूर्जिताय च पर्जन्याय प्रबुद्धाय प्रदानपुरुषाय च पद्माभाय सुनाभाय पद्मनाभाय मानिने पद्मनेत्राय पद्माय पद्मायापतये नमः। पद्मोदराय भूताय पद्मकल्पोद्भवाय च नमो हृत्पद्मभासाय भूपद्मोद्धरणाय च शब्दब्रह्मस्वरूपाय ब्रह्मरूपधराय च ब्रह्मणे ब्रह्मरूपाय पद्मनेत्राय ते नमः। ब्रह्मदाय ब्राह्मणाय ब्रह्म ब्रह्मात्मने नमः। सुब्रह्मण्याय देवाय ब्रह्मण्याय त्रिवेदिने परब्रह्मस्वरूपाय पञ्चब्रह्मात्मने नमः। नमस्ते ब्रह्मशिरसे तथा श्वशिरसे नमः। अतर्पशिरसे नित्यम् अशनिप्रमिताय च नमस्ते तीक्ष्णदंष्ट्राय घोराय ललिताय च लावण्याय रविद्राय नमस्ते वासखाय च लक्षणज्ञाय लक्ष्याय लक्षणाय नमो नमः। लसद्धीप्ताय वित्ताय विष्णवे परविष्णवे वृष्णिमूलाय कृष्णाय श्रीमहाविष्णवे नमः। पश्यामि त्वां महासिंहं हारिणं वनमालिनं किरीटिनं कुण्डलिनं सर्वाङ्गं सर्वतोमुखम् सर्वतःपाणिपादोरुं सर्वतोक्षिशिरोमुखम्। सर्वेश्वरं सदा तुष्टं समर्थं समरप्रियम् बहुयोजन विस्तीर्णं बहुयोजनमायतम् बहुयोजन हस्ताङ्घ्रिं बहुयोजन नासिकम् महारूपं महावक्त्रं महादंष्ट्रं महाभुजम् महानादं महारौद्रं महाकायं महाबलम् आनाभेर्ब्रह्मणोरूपम् आगलात् वैष्णवं तदा आशीर्षाद्रुद्रमीशानं तदग्रे सर्वतः शिवम्। नमोऽस्तु नारायण नारसिंह, नमोऽस्तु नारायण वीरसिंह, नमोऽस्तु नारायण क्रूरसिंह, नमोऽस्तु नारायण दिव्यसिंह, नमोऽस्तु नारायण व्याघ्रसिंह, नमोऽस्तु नारायण पुच्छसिंह, नमोऽस्तु नारायण पूर्णसिंह, नमोऽस्तु नारायण रुद्रसिंह, नमो नमो भीषण भद्रसिंह, नमो नमो विज्वलनेत्रसिंह, नमो नमो कुम्भितभूतसिंह, नमो नमो निर्मलचित्रसिंह, नमो नमो निर्जितकालसिंह, नमो नमः कल्पितकल्पसिंह, नमो नमः कामदकामसिंह, नमो नमस्ते भुवनैकसिंह। द्यावापृथिव्योरिदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रत्यथितं महात्मन्। अमीहि त्वासुरसङ्घा विशन्ति केचित् पीता प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा मुनयः सिद्धसङ्घाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः। रुद्रादित्या वसवो ये च साध्याः विश्वे देवा मरुतश्चुष्ममाश्च गन्धर्वयक्षासुरसिद्धसङ्घा वीक्षन्ति त्वां विस्मिताश्चैव सर्वे। लेलिह्यसेऽघसमानः समन्ताद् लोकान् समग्रान् पदनिर्वदद्भिः तेजोभिरापूर्य जगत्समग्रम् वासस्तमोग्रामतपन्ति विष्णो। भविष्णुस्त्वं सहिष्णुस्त्वं भ्राजिष्णुर्जिष्णुरेव च पृथिवी ह्यन्तरिक्षं त्वं पर्वतारण्यमेव च खमाकाष्ठापि लिप्तस्त्वं मुहूर्तप्रहरादिकम् अहोरात्रं त्रिसन्ध्यं च पक्षमासत्तु वत्सराः युगादिर्युगभेदस्त्वं संयुगो युगसन्धयः नित्यं नैमित्तिकं दैनं महाप्रलयमेव च करणं कारणं कर्ता भर्ता हर्ता त्वमीश्वरः सत्कर्ता सत्कृतिर्गोप्ता सच्चिदानन्द विग्रहः अनस्तं प्राणिनां प्रत्यक् आत्मा त्वं सर्वदेहिनां सुज्योतिस्त्वं परं ज्योतिरात्मज्योति सनातनः ज्योतिर्लोकस्वरूपस्त्वं ज्योतिर्यज्ज्योतिषां पतिः स्वाहाकारः स्वधाकारो वषट्कारः कृपाकरः अन्तकारो निराकारो वेदाकारश्च शङ्करः अकारादिहकारान्त ओङ्कारो लोककारकः एकात्मा त्वमनेकात्मा चतुरात्मा चतुर्भुजः चतुर्मूर्तिश्चतुर्दंष्ट्रश्चतुर्वेदमयोत्तमः लोकप्रियो लोकगुरुर्लोकेशो लोकनायकः लोकसाक्षी लोकपतिर्लोकात्मा लोकलोचनः लोकाधारो बृहल्लोको लोकालोकमयो विभुः लोककर्ता विश्वकर्ता कृतावर्तकृता नमः अनादिस्त्वम् अनन्तस्त्वम् अभूतो भूतविग्रहः स्तुतिस्तुत्यस्तव प्रीतस्होता नेता नियामकः त्वं गतिस्त्वं मतिर्मह्यं पिता माता गुरुः सखा सुहृत्तश्चात्मरूपस्त्वं त्वां विना नास्ति मे गतिः। नमस्ते मन्त्ररूपाय अस्त्ररूपाय ते नमः बहुरूपाय रूपाय पञ्चरूपधराय च भद्ररूपाय रूढाय योगरूपाय योगिने समरूपाय योगाय योगपीठस्थिताय च योगगम्याय संज्ञाय ज्ञानगम्याय ध्यायिने एतद्गम्याय धाम्ने तद्धामानि पतये नमः। गदाधराय धर्माय धारणाभिरताय च नमो धात्रे च सन्धात्रे विधात्रे च धराय च दामोदराय धान्ताय दानवन्तकराय च नमः संसारवैद्याय भेषजाय नमो नमः। श्रीरत्वजाय शीताय वाताय प्रविधाय च सारस्वताय संसारनाशनाय क्षमालिने असिचर्मधरायैव षट्कर्म निरताय च विकर्माय सुकर्माय परकर्म विघातिने सुशर्मणे मन्मताय नमो वर्माय वर्मिणे हरिचर्मवसानाय करालवदनाय च कवये पद्मधर्माय भूतधर्मगुणानिधे ब्रह्मगर्भाय धर्माय बृहद्धर्माय धूर्जटे नमस्ते विश्वधर्माय श्रीगर्भाय जितानये नमो हिरण्यगर्भाय हिरण्यकवचाय च हिरण्यवर्णदेहाय हिरण्याक्षविनाशिने हिरण्यकशिपोर्हन्त्रे हिरण्यगजनाय च हिरण्यवेतसे तुभ्यं हिरण्यवदनाय च नमो हिरण्यशृङ्गाय निःशृङ्गाय च शृङ्गिने भैरवाय सुकेशाय भीषणाय चन्द्रमालिने चण्डाय तुण्डमालाय नमो दण्डधराय च अखण्डतत्त्वरूपाय कमण्डलुधराय च नमस्ते खण्डसिंहाय सत्यसिंहाय ते नमः। नमस्ते श्वेतसिंहाय पीतसिंहाय ते नमः। नीलसिंहाय नीलाय रक्तसिंहाय ते नमः। नमो हारिद्रसिंहाय धूम्रसिंहाय ते नमः। मूलसिंहाय मूलाय बृहत्सिंहाय ते नमः। पातालस्थितसिंहाय नमः पर्वतवासिने नमो जलस्थसिंहाय अन्तरिक्षस्थिताय च कालाग्निरुद्रसिंहाय चण्डसिंहाय ते नमः। अनन्तसिंहसिंहाय अनन्तगतये नमः। नमो विचित्रसिंहाय बहुसिंहस्वरूपिणे अभयङ्करसिंहाय नरसिंहाय ते नमः। नमोऽस्तु सिंहराजाय नारसिंहाय ते नमः। सप्तपिनेकलायैव सप्तधामस्वरूपिणे सप्तलोकान्तरस्थाय सप्तस्वरमयाय च सप्तार्चीरूपदंष्ट्राय सप्ताश्वररूपिणे सप्तवायुस्वरूपाय सप्तछन्दोमयाय च स्वच्छाय स्वच्छरूपाय स्वच्छन्दाय च ते नमः। श्रीवत्साय सुवेदाय श्रुतये श्रुतिमूर्तये शुचिश्रवाय शूराय सुप्रभाय सुधन्विने शुभ्राय सुरनाथाय सुलभाय शुभाय च सुदर्शनाय सूक्ष्माय विरुक्ताय नमो नमः। सुप्रभावस्वभावाय भवाय विभवाय च सुशाखाय विषादाय सुरुधाय सुखाय च सुरथाय सुसंष्टाय सुरताय सुधाय च साङ्ख्याय सुरमुख्याय प्रख्याताय प्रभाय च नमः खट्वाङ्गहस्ताय खेदमुद्गलमानये खगेन्द्राय मुखेन्द्राय नागेन्द्राय दुभाय च नागकेयूरहाराय नागेन्द्राय धमद्दिने नदीवासाय नग्नाय नानारूपधराय च नागेश्वराय नागाय नमिताय नराय च नागान्तकलभायैव नरनारायणाय च नमो मत्स्यस्वरूपाय कच्छपाय नमो नमः। नमो यज्ञवराहाय नरसिंहाय ते नमः। विक्रमाक्रान्तलोकाय वामनाय महौजसे नमो भार्गवरामाय रावणान्तकराय च नमस्ते बलरामाय कंसप्रध्वंसकारिणे बुद्धाय बुद्धरूपाय तीक्ष्णरूपाय कल्किने आत्रेयाय अग्निनेत्राय कपिलाय द्विजाय च क्षेत्राय पशुपालाय पशुपत्ताय ते नमः। गृहस्थाय वनस्थाय यतये ब्रह्मचारिणे स्वर्गापवर्गधात्रे च तत्मोक्त्रे च मुमुक्षवे शालग्रामनिवासाय क्षीराब्धिशयनाय च श्रीशैलाद्रिनिवासाय शैलावासाय ते नमः। योगिहृत्पद्मवासाय महाहासाय ते नमः। गुहावासाय मुख्याय गुप्ताय गुरवे नमः। नमो मूलाधिवासाय नीलवस्त्रधराय च पीतवस्त्राय शस्त्राय रक्तवस्त्रधराय च रक्तमालाविभूषाय रक्तगन्धानुलेपिने धुरन्धराय धूर्ताय दुर्धराय नराय च दुर्मदाय दुरन्ताय दुर्धराय नमो नमः। दुर्निरीक्षाय निष्ठाय दुर्दर्शाय द्रुमाय च दुर्वेदाय दुराणाय दुर्लभाय नमो नमः। भुक्ताय धिक्कभक्ताय अभृक्तनयनाय च उन्मत्ताय प्रमत्ताय नमो विज्ञानये नमः। रसज्ञाय रसेषाय आरक्तरसनाय च पत्याय परितोषाय रत्याय रसिकाय च ऊर्ध्वकेशोर्ध्वरूपाय नमस्ते चोर्ध्वरेतसे ऊर्ध्वसिंहाय सिंहाय नमस्ते चोर्ध्वबाहवे पुनःप्रध्वंसकायैव शङ्खचक्रधराय च गदापद्मधरायैव पञ्चबाणधराय च कामेश्वराय कामाय कामपानाय कामिने नमः कामविहाराय कामरूपधराय च सोमसूर्याग्निनेत्राय सोमपाय नमो नमः। नमः सोमाय वामाय वामदेवाय ते नमः। सामस्वराय सौम्याय भक्तिगम्याय वै नमः। कूष्माण्डगणनाथाय सर्वश्रेयस्कराय च भीष्माय भीकरायैव भीमविक्रमणाय च मृगग्रीवाय जीवाय चितायाजितकारिणे जटिने जामदग्न्याय नमस्ते जातवेदसे जपाकुसुमवर्णाय जप्याय जपिताय च जरायुधाय स्वेदजायोद्भिज्जाय च जनार्दनाय रामाय जानकी जनकाय च जराजन्मादिघोराय प्रद्युम्नाय प्रमोदिने जिह्वारौद्राय रुद्राय वीरभद्राय ते नमः। छिद्रूपाय समुद्राय खद्रुद्राय प्रचेतसे इन्द्रियायेन्द्रियज्ञाय नमोऽस्मिन्द्रानुजाय च अतीन्द्रियाय सान्द्राय इन्दिरापतये नमः। ईशानाय च ईर्याय ईशिताय इनाय च व्योमात्मने च व्योम्ने च नमस्ते व्योमकेशिने व्योमादानाय च व्योमभक्तायासुरधामिने नमस्ते व्योमदंष्ट्राय व्योमवासाय ते नमः। सुकुमाराय माराय शुभाचाराय वै नमः। विश्वाय विश्वरूपाय नमो विश्वात्मकाय च ज्ञानात्मकाय ज्ञानाय विश्वेशाय परात्मने एकात्मने नमस्तुभ्यं नमस्ते द्वादशात्मने चतुर्विंशतिरूपाय पञ्चविंशतिमूर्तये षड्विंशदात्मने नित्यं सप्तविंशतिकात्मने धर्मार्थकाममोक्षाय विमुक्ताय नमो नमः। भावशुद्धाय सिद्धाय साध्याय शरभाय च प्रबोधाय सुबोधाय नमो बुद्धिप्रियाय च स्निग्धाय च विधत्ताय मुग्धाय मुनये नमः। प्रियंवदाय प्रियश्रवाय श्रुत्स्रुवाय श्रिताय च गृहेशाय महेशाय ब्रह्मेशाय नमो नमः। श्रीधराय सुकीर्ताय हयग्रीवाय ते नमः। उग्राय उग्रवेगाय उग्रकर्मरताय च उग्रनेत्राय व्यग्राय समग्रगुणगामिने बालग्रह विनाशाय पिशाचग्रहदामिने दुष्टग्रह निहन्त्रे निग्रहानुग्रहाय च वृषध्वजाय वृष्ण्याय वृषाय वृषभाय च उग्रश्रवाय शान्ताय नमः श्रुतिधराय च नमस्ते देवदेवेश नमस्ते मधुसूदन नमस्ते पुण्डरीकाक्ष नमस्ते दुरितक्षय नमस्ते करुणासिन्धो नमस्ते समितिञ्जय नमस्ते नरसिंहाय नमस्ते गरुडध्वज यज्ञनेत्र नमस्तेऽस्तु कालध्वज जयध्वज अग्निनेत्र नमस्तेऽस्तु नमस्ते यमनप्रिय महामित्र नमस्तेऽस्तु नमस्ते भक्तवत्सल धर्मनेत्र नमस्तेऽस्तु नमस्ते करुणाकर पुण्यनेत्र नमस्तेऽस्तु नमस्ते विष्टदायक नमो नमस्ते जयसिंहरूप नमो नमस्ते नरसिंहरूप नमो नमस्ते रणसिंहरूप नमो नमस्ते नरसिंहरूप। उद्युक्तकल्पितं दैत्यं निहत्याजौ सुरद्विषम् देवकार्यं महत्कृत्वा गर्जसे स्वात्मतेजसा अतिरौद्रमिदं रूपं दुःसहं दुरतिक्रमम् दृष्ट्वा तु शङ्किता सर्वा देवतास्माम् उपागताः। एतान् पश्य महेशानं ब्रह्माणं मां शचीपतिम्। धिक्पालान् द्वादशादित्यान् रुद्रान् पुरदराक्षसान् सर्वान् ऋषिगणान् सप्त मातृर्गौरीं सरस्वतीं लक्ष्मीं नधीश्च तीर्थानि रतिं भूतगणान्यपि। प्रसीदत्वं महासिंह उग्रभावम् इमं त्यज प्रकृतिस्थोपपत्नं हि शान्तभावं च धारय। यद्युक्त्वा दण्डवत्पौनौ पपातः स पितामहः। प्रसीदत्वं प्रसीदत्वं प्रसीदेति पुनः पुनः।